मंडितकरां या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा निःशेषजाड्यापहा। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्य अखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणस्त्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। देव शब्द देवः देवौ देवाः देवं देवौ देवान् देवेन देवाभ्यां देवैः देवाय देवाभ्यां देवेभ्यः देवात् देवाभ्यां देवेभ्यः देवस्य देवयोः देवानां देवे देवयोः देवेषु हे देव हे देवौ हे देवाः। इकारांत पुल्लिंग हरि शब्द हरि हरि हरयः हरिं हरि हरीन् हरिणा हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हरयोः हरीणां हरौ हरयोः हरीषु हे हरे हे हरि हे हरयः। ईकारांत पुल्लिंग पति शब्द पति पति पतयः पतिं पति पतीन् पत्या पतिभ्यां पतिभिः पत्ये पतिभ्यां पतिभ्यः पत्युः पतिभ्यां पतिभ्यः पत्युः पत्योः पतीनां पत्यो पत्योः पतिषु हे पते हे पति हे पतयः। उकारांत पुल्लिंग गुरु शब्द गुरु गुरु गुरवः गुरुं गुरु गुरून् गुरुणा गुरुभ्यां गुरुभिः गुरवे गुरुभ्यां गुरुभ्यः गुरोः गुरुभ्यां गुरुभ्यः गुरोः गुर्वोः गुरूणां गुरौ गुर्वोः गुरुषु हे गुरो हे गुरु हे गुरवः। ऋकारांत पुल्लिंग पितृ शब्द पिता पितरौ पितरः पितरं पितरौ पितॄन् पित्रा पितृभ्यां पितृभिः पित्रे पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पित्रोः पितॄणां पितरि पित्रोः पितृषु हे पितः हे पितरौ हे पितरः। ऋकारांत पुल्लिंग कर्तृ शब्द कर्ता कर्तारौ कर्तारः कर्तारं कर्तारौ कर्तॄन् कर्त्रा कर्तृभ्यां कर्तृभिः कर्त्रे कर्तृभ्यां कर्तृभ्यः कर्तुः कर्तृभ्यां कर्तृभ्यः कर्तुः कर्त्रोः कर्तॄणां कर्तरि कर्त्रोः कर्तृषु हे कर्तः हे कर्तारौ हे कर्तारः। उकारांतः पुल्लिंग आत्मभू शब्द आत्मभू आत्मभुवौ आत्मभुवः आत्मभुवम् आत्मभुवौ आत्मभुवः आत्मभुवा आत्मभूभ्याम् आत्मभूभिः आत्मभुवे आत्मभूभ्याम् आत्मभूभ्यः आत्मभुवः आत्मभूभ्याम् आत्मभूभ्यः आत्मभुवः आत्मभुवोः आत्मभुवाम् आत्मभुवि आत्मभुवोः आत्मभूषु हे आत्मभुः हे आत्मभुवौ हे आत्मभुवः। ओकारांत पुल्लिंग गो शब्द गौः गावौ गावः गां गावौ गः गवा गोभ्यां गोभिः गवे गोभ्यां गोभ्यः गोः गोभ्यां गोभ्यः गोः गवोः गवाम् गवी गवोः गोषु हे गौः हे गावौ हे गावः। नकारांत पुल्लिंग महिमन् शब्द महिमा महिमानौ महिमानः महिमानं महिमानौ महिम्नः महिम्ना महिमभ्यां महिमभिः
महिम्ने महिमभ्यां महिमभ्यः महिम्नः महिमभ्यां महिमभ्यः महिम्नः महिम्नोः महिम्नाम् महिम्नि महिमनि महिम्नोः महिमसु हे महिमन् हे महिमानौ हे महिमानः। नकारांत पुल्लिंगः राजन् शब्द राजा राजानौ राजानः राजानं राजानौ राज्ञः राज्ञा राजभ्यां राजभिः राज्ञे राजभ्यां राजभ्यः राज्ञः राजभ्यां राजभ्यः राज्ञः राज्ञोः राज्ञां राज्ञी राजनी राज्ञोः राजसु हे राजन् हे राजानौ हे राजानः। नकारांतः पुल्लिंगः ब्रह्मन् शब्दः ब्रह्मा ब्रह्माणौ ब्रह्माणः ब्रह्माणं ब्रह्माणौ ब्रह्मणः ब्रह्मणा ब्रह्मा ब्रह्मभ्यां ब्रह्मभिः ब्रह्मणे ब्रह्मभ्यां ब्रह्मभ्यः ब्रह्मणः ब्रह्मभ्यां ब्रह्मभ्यः ब्रह्मणः ब्रह्मणोः ब्रह्मणां ब्रह्मणि ब्रह्मणोः ब्रह्मसु हे ब्रह्मन् हे ब्रह्माणो हे ब्रह्माणः। इन्नन्तः पुल्लिंगः गुणिन् शब्दः गुणी गुणिनौ गुणिनः गुणिनं गुणिनौ गुणिनः गुणिना गुणिभ्यां गुणिभिः गुणिने गुणिभ्यां गुणिभ्यः गुणिनः गुणिभ्यां गुणिभ्यः गुणिनः गुणिनोः गुणिनां गुणिनि गुणिनोः गुणीषु हे गुणिन् हे गुणिनौ हे गुणिनः। एवमेव ज्ञानिन् तपस्विन् त्यागिन् धनिन् मंत्रिन् रोगिन् लोभिन् इत्यादीनाम् इन्नन्तानां पुल्लिंगानां शब्दानामपि रूपाणि भवन्ति। सकारान्तः पुल्लिंगः विद्वस् शब्दः विद्वान् विद्वांसौ विद्वांसः विद्वांसं विद्वांसौ विदुषः विदुषा विद्वद्भ्यां विद्वद्भिः विदुषे विद्वद्भ्यां विद्वद्भ्यः विदुषः विदुषः विद्वद्भ्यां विद्वद्भ्यः विदुषः विदुषोः विदुषां विदुषि विदुषोः विद्वत्सु हे विद्वन् हे विद्वांसौ हे विद्वांसः। सकारांतः पुल्लिंगः चंद्रमस् शब्दः चंद्रमा चंद्रमसौ चंद्रमसः चंद्रमसं चंद्रमसौ चंद्रमसः चंद्रमसा चंद्रमोभ्यां चंद्रमोभिः चंद्रमसे चंद्रमोभ्यां चंद्रमोभ्यः चंद्रमसः चंद्रमोभ्यां चंद्रमोभ्यः चंद्रमसः चंद्रमसोः चंद्रमसां चंद्रमसि चंद्रमसोः चंद्रमस्सु हे चंद्रमः हे चंद्रमसौ हे चंद्रमसः। आकारांत स्त्रीलिंगः रमा शब्द फेमिनिन जेंडर रमा रमे रमाः रमां रमे रमाः रमया रमाभ्यां रमाभिः रमायै रमाभ्यां रमाभ्यः रमायाः रमाभ्यां रमाभ्यः रमायाः रमयोः रमाणां रमायां रमयोः रमासु हे रमे हे रमे हे रमाः। इकारान्तः स्त्रीलिंगः मती शब्द मतिः मती मतयः मतिं मती मतीः मत्या मतिभ्यां मतिभिः मत्यै मतये मतिभ्यां मतिभ्यः मत्याः मतेः मतिभ्यां मतिभ्यः मत्याः मतेः मत्योः मतीनां मत्यां मतौ मत्योः मतीषु हे मते हे मती हे मतयः।
उकारान्तः स्त्रीलिङ्गः धेनु शब्दः। धेनुः, धेनू, धेनवः, धेनुं, धेनू, धेनूः, धेन्वा, धेनुभ्यां, धेनुभिः, धेन्वै, धेनवे, धेनुभ्यां, धेनुभ्यः, धेन्वाः, धेनोः, धेनुभ्यां, धेनुभ्यः, धेन्वाः, धेनोः, धेन्वोः, धेनूनां, धेन्वां, धेनौ, धेन्वोः, धेनुषु, हे धेनो, हे धेनू, हे धेनवः। इकारांत पुल्लिंगः नदी शब्दः। नदी, नद्यौ, नद्यः, नदीं, नद्यौ, नदीः, नद्या, नदीभ्यां, नदीभिः, नद्यै, नदीभ्यां, नदीभ्यः, नद्यः, नदीभ्यां, नदीभ्यः, नद्यः, नद्योः, नदीनां, नद्यां, नद्योः, नदीषु, हे नदी, हे नद्यौ, हे नद्यः। इकारान्तः स्त्रीलिङ्गः स्त्री शब्दः। स्त्री, स्त्रियौ, स्त्रियः, स्त्रियं, स्त्रियौ, स्त्रियः, स्त्रिया, स्त्रीभ्यां, स्त्रीभिः, स्त्रियै, स्त्रीभ्यां, स्त्रीभ्यः, स्त्रियाः, स्त्रीभ्यां, स्त्रीभ्यः, स्त्रियाः, स्त्रियोः, स्त्रीणां, स्त्रियां, स्त्रियोः, स्त्रीषु, हे स्त्री, हे स्त्रियौ, हे स्त्रियः। ईकारान्तः स्त्रीलिङ्गः श्री शब्दः। श्रीः, श्रियौ, श्रियः, श्रियं, श्रियौ, श्रियः, श्रिया, श्री, श्रीभ्यां, श्रीभिः, श्रियै, श्रिये, श्रीभ्यां, श्रीभ्यः, श्रियाः, श्रियः, श्रीभ्यां, श्रीभ्यः, श्रियाः, श्रियः, श्रियोः, श्रीणां, श्रियाम्, हे श्रीः, हे श्रियो, हे श्रियः। अकारान्तः नपुंसकलिङ्गः फल शब्दः। फलं, फले, फलानि, फलं, फले, फलानि, फलेन, फलाभ्यां, फलैः, फलाय, फलाभ्यां, फलेभ्यः, फलात्, फलाभ्यां, फलेभ्यः, फलस्य, फलयोः, फलानां, फले, फलयोः, फलेषु, हे फल, हे फले, हे फलानि। इकारांत नपुंसकलिंग वारी शब्द। वारी, वारिणी, वारीणि, वारी, वारिणी, वारीणि, वारिणा, वारिभ्यां, वारिभिः, वारिणे, वारिभ्यां, वारिभ्यः, वारिणः, वारिभ्यां, वारिभ्यः, वारिणः, वारिणोः, वारीणां, वारिणी, वारिणोः, वारिषु, हे वारी, हे वारी, हे वारिणी, हे वारीणि। इकारांत नपुंसकलिंगः दधि शब्दः। दधि, दधिनी, दधीनि, दधि, दधिनी, दधीनि, दधना, दधिभ्यां, दधिभिः, दधने, दधिभ्यां, दधिभ्यः, दधनः, दधिभ्यां, दधिभ्यः, दधनः, दधनोः, दधनां, दधनी, दधिनी, दधनोः, दधिषु, हे दधे, हे दधि, हे दधिनी, हे दधीनि। उकारांत नपुंसकलिंगः मधु शब्द। मधु, मधुनी, मधूनि, मधु, मधुनी, मधूनि, मधुना, मधुभ्यां, मधुभिः, मधुने, मधुभ्यां, मधुभ्यः, मधुनः, मधुभ्यां, मधुभ्यः, मधुनः, मधुनोः, मधूनां, मधुनी, मधुनोः, मधुषु, हे मधो, हे मधु, हे मधुनी, हे मधूनि। अकारांत पुल्लिंग सर्वनाम सर्व शब्द।
सर्वः सर्वौ सर्वे सर्वं सर्वौ सर्वान् सर्वेण सर्वाभ्यां सर्वैः सर्वस्मै सर्वाभ्यां सर्वेभ्यः सर्वस्मात् सर्वाभ्यां सर्वेभ्यः सर्वस्य सर्वयोः सर्वेषां सर्वस्मिन् सर्वयोः सर्वेषु अकारान्तः पुल्लिङ्गः सर्वनाम पूर्वशब्द पूर्वः पूर्वौ पूर्वे पूर्वाः पूर्वं पूर्वौ पूर्वान् पूर्वेण पूर्वाभ्यां पूर्वैः पूर्वस्मै पूर्वाभ्यां पूर्वेभ्यः पूर्वस्मात् पूर्वात् पूर्वाभ्यां पूर्वेभ्यः पूर्वस्य पूर्वयोः पूर्वेषां पूर्वस्मिन् पूर्वे पूर्वयोः पूर्वेषु अकारान्तः स्त्रीलिंगः सर्वनाम सर्वा शब्द सर्वा सर्वे सर्वाः सर्वान् सर्वां सर्वे सर्वाः सर्वया सर्वाभ्यां सर्वाभिः सर्वस्यै सर्वाभ्यां सर्वाभ्यः सर्वस्याः सर्वाभ्यां सर्वाभ्यः सर्वस्याः सर्वयोः सर्वासां सर्वस्यां सर्वयोः सर्वासु मकारांत पुल्लिंगः सर्वनाम किम शब्दः कः कौ के कम कौ कान् केन काभ्यां कैः कस्मै काभ्यां केभ्यः प्रोनाउन्स कस्मात् काभ्यां केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु दिस आर WH क्वेश्चंस मकारांत स्त्रीलिंगः सर्वनाम किम शब्दः का के काः काम this is feminine gender who was that lady का सा काम के कहा कया काभ्यां काभिः कस्यै काभ्यां काभ्यः कस्याः काभ्यां काभ्यः कस्याः कयोः कासां कस्यां कयोः कासु मकारांत नपुंसकलिंग न्यूटर जेंडर सर्वनाम किम शब्दः व्हाट किम किम के कानि किम के कानि केन काभ्यां कैः कस्मै काभ्यां केभ्यः कस्मात् काभ्यां केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु मकारांत पुल्लिंग सर्वनाम इदं शब्दः अयम् इमौ इमे इमम् इमौ इमान् अनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः एषाम् अस्मिन् अनयोः एषु मकारांत स्त्रीलिंग सर्वनाम इदं शब्दः इयम् इमे इमाः इमम् इमे इमाः अनया आभ्याम् आभिः अस्यै आभ्याम् आभ्यः अस्याः आभ्याम् आभ्यः अस्याः अनयोः आसाम् अस्याम् अनयोः आसु मकरांत नपुंसकलिंगः सर्वनाम इदं शब्दः इदम् इमे इमानि इदम् इमे इमानि अनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः एषाम् अस्मिन् अनयोः एषु दकारांत पुल्लिंग सर्वनाम तद शब्दः सः तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु दकारांत स्त्रीलिंग सर्वनाम तद शब्दः सा ते ताः तां ते ताः तया ताभ्यां ताभिः फेमिनिन जेंडर तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्यां तयोः
तासु। दकारान्तः नपुंसकलिंग सर्वनाम तद शब्दः। तत्ते तानि, तत्ते तानि, तेन ताभ्यां तैः, तस्मै ताभ्यां तेभ्यः, तस्मात् ताभ्यां तेभ्यः, तस्य तयोः तेषां, तस्मिन् तयोः तेषु। दकारांत पुल्लिंग सर्वनाम एतद् शब्द। एषः, एतौ, एते, एतम्, एतौ, एतान्, एतेन, एताभ्याम्, एतैः, एतस्मै, एताभ्याम्, एतेभ्यः, एतस्मात्, एताभ्याम्, एतेभ्यः, एतस्य, एतयोः, एतेषाम्, एतस्मिन्, एतयोः, एतेषु। दकारांत स्त्रीलिंग सर्वनाम एतद् शब्द। एषा, एते, एताः, एताम्, एते, एताः, एतया, एताभ्याम्, एताभिः, एतस्यै, एताभ्याम्, एताभ्यः, एतस्याः, एताभ्याम्, एताभ्यः, एतस्याः, एतयोः, एतासाम्, एतस्याम्, एतयोः, एतासु। दकारांत नपुंसकलिंग सर्वनाम एतद् शब्दः। एतत्, एते, एतानि, एतत्, एते, एतानि, एतेन, एताभ्याम्, एतैः, एतस्मै, एताभ्याम्, एतेभ्यः, एतस्मात्, एताभ्याम्, एतेभ्यः, एतस्य, एतयोः, एतेषाम्, एतस्मिन्, एतयोः, एतेषु। दकारांत स्त्रीलिंग सर्वनाम अस्मत् शब्दः। अहम्, आवां, वयं, माम्, आवाम्, अस्मान्, मया, आवाभ्याम्, अस्माभिः, मह्यम्, आवाभ्याम्, अस्मभ्यम्, मत्, आवाभ्याम्, अस्मत्, मम, आवयोः, अस्माकम्, मयि, आवयोः, अस्मासु। दकारांत स्त्रीलिंग सर्वनाम युष्मत् शब्दः। त्वं, युवां, यूयं, त्वां, युवां, युष्मान्, त्वया, युवाभ्यां, युष्माभिः, तुभ्यं, युवाभ्यां, युष्मभ्यं, त्वत्, युवाभ्यां, युष्मत्, तव, युवयोः, युष्माकं, त्वयि, युवयोः, युष्मासु। द्वितीया विभक्ति त्वा, वां, वः। चतुर्थी ते, वां, वः। षष्ठी ते, वां, वः। तकारांत पुल्लिंग सर्वनाम भवत् शब्दः। भवान्, भवन्तौ, भवन्तः, भवन्तं, भवन्तौ, भवतः, भवता, भवद्भ्यां, भवद्भिः, भवते, भवद्भ्यां, भवद्भ्यः, भवतः, भवद्भ्यां, भवद्भ्यः, भवतः, भवतोः, भवतां, भवति, भवतोः, भवत्सु। धातु रूपाणि भूसत्तायां भवति, भवतः, भवन्ति, भवसि, भवथः, भवथ, भवामि, भवावः, भवामः। दिस वाज लट लकार। लोट लकार भवतु, भवतां, भवन्तु, भव, भवतात्, भवतं, भवत, भवानि, भवाव, भवाम। लंग लकार अभवत्, अभवताम्, अभवन्, अभवः, अभवतम्, अभवत, अभवम्, अभवाव, अभवाम। विधिलिंग लकार भवेत्, भवेताम्, भवेयुः, भवेः, भवेतम्, भवेत, भवेयम्, भवेव, भवेम। लिट् लकार भविष्यति, भविष्यतः, भविष्यन्ति, भविष्यसि, भविष्यथः, भविष्यथ, भविष्यामि, भविष्यावः, भविष्यामः। लिट् लकार अभविष्यत्, अभविष्यताम्, अभविष्यन्, अभविष्यः, अभविष्यतम्, अभविष्यत, अभविष्यम्, अभविष्याव, अभविष्याम। असभुवि अस्ति, स्तः, सन्ति, असि, स्थः, स्थ, अस्मि, स्वः, स्मः। लोट लकार अस्तु, स्तात्, स्तां, सन्तु, एधि, स्तात्, स्तं, स्तः, असानि, असाव, असाम। लंग लकार आसीत्, आस्ताम्, आसन्,
आसीः आस्तम आस्त आसम आस्व आस्म विधिलिंग लकार स्यात् स्यातां स्युः स्याः स्यातं स्यात स्याम स्याव स्याम डुक्रीकरण करोति कुरुतः कुर्वन्ति करोषि कुरुतः कुरुथ करोमि कुर्वः कुर्मः लोट लकारः करोतु कुरुतात् कुरुतां कुर्वन्तु कुरु कुरुतात् कुरुतं कुरुत करवाणि करवाव करवाम अकरोत् अकुरुताम् अकुर्वन् अकरोः अकुरुतम् अकुरुत अकरवम् अपूर्व अकूर्म विधिलिंग लकारः कुर्यात् कुर्यातां कुर्युः कुर्याः कुर्यातं कुर्यात कुर्याम कुर्याव कुर्याम लृट् लकारः करिष्यति करिष्यतः करिष्यन्ति करिष्यसि करिष्यतः करिष्यथ करिष्यामि करिष्यावः करिष्यामः लृङ् लकारः अकरिष्यत् अकरिष्यताम् अकरिष्यन् अकरिष्यः अकरिष्यतम् अकरिष्यत अकरिष्यम् अकरिष्याव अकरिष्याम दुदाए दाने लट् लकारः ददाति दत्तः ददति ददासि दत्तः दत्थ ददामि दद्वः दद्मः लोट लकारः ददातु दत्तात् दत्तां ददतु देहि दत्तात् दत्तं दत्त ददानि ददाव ददाम लङ् लकारः अददात् अदत्ताम् अददुः अददाः अदत्तम् अदत्त अददाम् अदद्व अदद्म विधिलिंग लकारः दद्यात् दद्यातां दद्युः दद्याः दद्यातं दद्यात दद्यां दद्याव दद्याम लृट् लकारः दास्यति दास्यतः दास्यन्ति दास्यसि दास्यथः दास्यथ दास्यामि दास्यावः दास्यामः लृङ् लकारः अदास्यत् अदास्यताम् अदास्यन् अदास्यः अदास्यतम् अदास्यत अदास्यम् अदास्याव अदास्याम ज्ञा अवबोधने लट् लकार जानाति जानीतः जानन्ति जानासि जानीतः जानीथ जानामि जानीव जानीम लोट लकारः जानातु जानीतात् जानीतां जानन्तु जानीहि जानीतात् जानीतं जानीत जानानि जानाव जानाम लङ् लकारः अजानात् अजानीताम् अजानन् अजानाः अजानीताम् अजानीत अजानाम् अजानीव अजानीम विधिलिंग लकारः जानीयात् जानीयातां जानीयुः जानीयाः जानीयातं जानीयात जानीयाम जानीयाव जानीयाम लृट् लकारः ज्ञास्यति ज्ञास्यतः ज्ञास्यन्ति ज्ञास्यसि ज्ञास्यथः ज्ञास्यथ ज्ञास्यामि ज्ञास्यावः ज्ञास्यामः लृङ् लकारः अज्ञास्यत् अज्ञास्यताम् अज्ञास्यन् अज्ञास्यः अज्ञास्यतम् अज्ञास्यत अज्ञास्यम् अज्ञास्याव अज्ञास्याम जागृ निद्राक्षय जागर्ति जागृतः जाग्रन् जागृति जागर्सि जागृतः जागृत जागर्मि जागृवः जागृमः लोट लकारः जागर्तु जागृतात् जागृतां जागृतु जागृहि जागृतात् जागृतं जागृत जागराणि जागराव जागराम लङ् लकारः अजागः अजागृताम् अजागरुः अजागः अजागृतम् अजागृत अजागरम् अजागृव अजागृम विधिलिंग लकारः जागृयात् जागृयातां जागृयुः जागृयाः जागृयातं जागृयात जागृयाम
जागृयाव, जागृयाम। लृट् लकार जागरिष्यति, जागरिष्यतः, जागरिष्यन्ति, जागरिष्यसि, जागरिष्यतः, जागरिष्यथ, जागरिष्यामि, जागरिष्यावः, जागरिष्यामः। लिंग लकार अजागरिष्यत, अजागरिष्यत, अजागरिष्यताम, अजागरिष्यन्, अजागरिष्यतः, अजागरिष्यतम, अजागरिष्यत, अजागरिष्यम, अजागरिष्याव, अजागरिष्याम। शक्रि शक्तो शक्नोति, शक्नुतः, शक्नुवन्ति, शक्नोषि, शक्नुतः, शक्नुथ, शक्नोमि, शक्नुवः, शक्नुमः। लोट लकार शक्नोतु, शक्नुतात्, शक्नुताम, शक्नुवन्तु, शक्नुहि, शक्नुतात्, शक्नुतम, शक्नुत, शक्नवानि, शक्नवाव, शक्नवाम। लङ् लकार अशक्नोत्, अशक्नुताम्, अशक्नुवन्, अशक्नोः, अशक्नुतम्, अशक्नुत, अशक्नवम्, अशक्नुव, अशक्नुम। विधिलिम लकार शक्नुयात्, शक्नुयाताम्, शक्नुयुः, शक्नुयाः, शक्नुयातम्, शक्नुयात, शक्नुयाम, शक्नुयाव, शक्नुयाम। लृट् लकार शक्ष्यति, शक्ष्यतः, शक्ष्यन्ति, शक्ष्यसि, शक्ष्यथः, शक्ष्यत, शक्ष्यामि, शक्ष्यावः, शक्ष्यामः। लिंग लकार अशक्ष्यत्, अशक्ष्यताम्, अशक्ष्यन्, अशक्ष्यः, अशक्ष्यतम्, अशक्ष्यत, अशक्ष्यम्, अशक्ष्याव, अशक्ष्याम। वदि अभिवादन स्तुत्योः वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देथे, वन्दध्वे, वन्दे, वन्दावहे, वन्दामहे। लोट लकार वन्दताम्, वन्देताम्, वन्दन्ताम्। वन्दस्व, वन्देथाम्, वन्दध्वम्, वन्दै, वन्दावहै, वन्दामहै। लङ् लकार अवन्दत, अवन्देताम्, अवन्दन्त, अवन्दथाः, अवन्देथाम्, अवन्दध्वम्, अवन्दे, अवन्दावहि, अवन्दामहि। विधिलिम लकार वन्देत, वन्देयाताम्, वन्देरन्, वन्देथाः, वन्देयाथाम्, वन्देध्वम्, वन्देय, वन्देवहि, वन्देमहि। लृट् लकार वन्दिष्यते, वन्दिष्येते, वन्दिष्यन्ते, वन्दिष्यसे, वन्दिष्येथे, वन्दिष्यध्वे, वन्दिष्ये, वन्दिष्यावहे, वन्दिष्यामहे। लिंग लकार अवन्दिष्यत, अवन्दत, अवन्देताम्, अवन्दन्त, अवन्दथाः। लोट लङ् लकार अवन्दथाः, अवन्देथाम्, अवन्दध्वम्, अवन्दे, अवन्दावहि, अवन्दामहि। विधिलिंग लकार वन्देत, वन्देयाताम्, वन्देरन्, वन्देथाः, वन्देयाथाम्, वन्देध्वम्, वन्देय, वन्देवहि, वन्देमहि। लिंग लकार वन्दिष्यते, वन्दिष्येते, वन्दिष्यन्ते, वन्दिष्यसे, वन्दिष्येथे, वन्दिष्यध्वे, वन्दिष्ये, वन्दिष्यावहे, वन्दिष्यामहे। लिंग लकार अवन्दिष्यत, अवन्दिष्येताम्, अवन्दिष्यन्त, अवन्दिष्यथाः, अवन्दिष्येथाम्, अवन्दिष्यध्वम्, अवन्दिष्ये, अवन्दिष्यावहि,
avandishamahi. So we'll conclude it here. I have to leave now. I hope you could follow it, what I read. Ji, Prabhuji. Yes, Prabhu. The Yes, Dhatu Prabhu. Rupas, the Dhatu don't hear Rupas, you. I will have to work on. You could follow it, I could follow, but I have to practice Ramdas? the longer words. Are you mute or what? Prabhu not hearing you. Huh? Not me, Viram Prabhu, yourself. He was asking if you had problems with the Dhatu so you could read it through. No, Prabhu, I can understand. I can follow you to read it. You could follow me, right? Yes, Prabhu. Oh, very good. Yeah, so you will memorize when you will read it fast. Just by reading slowly in the beginning, it's fine. But if you want to memorize, you have to read it like a poetry. Devaha devo devaha devam devo devan devena devabhyam devaihi devaya devabhyam devibhyah devad devabhyam devibhyah devasya devayoh devanam deve devayoh deveshtu. He deva he devo he deva. Yes, So Prabhu. gradually it will come, and until that comes, you should continue reading. Then only you will memorize. Okay? Yes, Prabhu. Yes, Prabhu. We'll meet again tomorrow, hopefully same time 6:30. Yeah? Okay, Hare Prabhu. Okay, Prabhu. Hare Krishna. Thank you very much. Hari Bol.